ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां चतुस्त्रिंशः पाठः। चतुस्त्रिंशः अकारान्तः पुल्लिङ्गः चतुस्त्रिंशः शब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। चतुस्त्रिंशः विशेषणं पाठः विशेष्यः। चत्वारः च त्रिंशच्च चतुस्त्रिंशत्। चतुस्त्रिंशतां पूर्णः चतुस्त्रिंशः। 34वां पाठ। सत्यवादी बंदी। सत्यवादी नकारान्तः पुल्लिङ्गः सत्यवादिन् शब्दः प्रथमा विभक्तिः एकवचनं। बंदी नकारान्तः पुल्लिङ्गः बन्दिन् शब्दः प्रथमा विभक्तिः एकवचनं। सत्यवादी विशेषणं बंदी विशेष्यः। सत्यं वदितुं शीलं यस्य सः सत्यवादी। सत्य बोलने वाला बंदी। आसीत् खलु सिंहवर्मा नाम कस्यचिन् नगरस्य अधिपतिः। आसीत् असभुवि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। खलु अव्ययः सिंहवर्मा नकारान्तः पुल्लिङ्गः सिंहवर्मन् शब्दः प्रथमा विभक्तिः एकवचनं। नाम नकारान्तः नपुंसकलिङ्ग नामन् शब्दः प्रथमा विभक्तिः एकवचनं। कस्यचित् अव्ययः नगरस्य अकारान्तः नपुंसकलिङ्ग नगरशब्दः षष्ठी विभक्तिः एकवचनं। अधिपतिः इकारान्तः पुल्लिङ्गः अधिपतिशब्दः प्रथमा विभक्तिः एकवचनं। सिंहवर्मा नाम का किसी नगर का स्वामी था। वृद्धत्वम् आपन्नः स सकलं राज्यभारं सुशीले गुणवती तनये स्थापितवान्। वृद्धत्वम् अकारान्तः नपुंसकलिङ्ग वृद्धत्व शब्दः द्वितीया विभक्तिः एकवचनं। आपन्नः अकारान्तः पुल्लिङ्गः आपन्न शब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। सकलम् अकारान्तः पुल्लिङ्गः सकल शब्दः द्वितीया विभक्तिः एकवचनं। राज्यभारम् अकारान्तः पुल्लिङ्गः राज्यभार शब्दः द्वितीया विभक्तिः एकवचनं। सुशीले अकारान्तः पुल्लिङ्गः सुशील शब्दः सप्तमे विभक्तिः एकवचनं। गुणवती तकारान्तः पुल्लिङ्गः गुणवत् शब्दः सप्तमे विभक्तिः एकवचनं। तनये अकारान्तः पुल्लिङ्गः तनय शब्दः सप्तमे विभक्तिः एकवचनं। स्थापितवान् तकारान्तः पुल्लिङ्गः स्थापितवत् शब्दः प्रथमा विभक्तिः एकवचनं। सकलं विशेषणं राज्यभारं विशेष्यः। सुशीले गुणवती विशेषणे तनये विशेष्यः। वृद्धत्व को प्राप्त हुआ वह राज्य के सारे भार को सुशील गुणवान पुत्र पर डाला। राज्यस्य भारः राज्यभारः तं राज्यभारम्। स च युवराजो अखिलं राज्यतन्त्रम् अवालोकयत्। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः युवराजः अकारान्तः पुल्लिङ्गः युवराज शब्दः प्रथमा विभक्तिः एकवचनं। अखिलम् अकारान्तः नपुंसकलिङ्ग अखिल शब्दः द्वितीया विभक्तिः एकवचनं। राज्यतन्त्रम् अकारान्तः नपुंसकलिङ्ग राज्यतन्त्र शब्दः द्वितीया विभक्तिः एकवचनं। अवालोकयत् अवपूर्वक लोक्रि दर्शने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सः विशेषणं युवराजः विशेष्यः। अखिलं विशेषणं राज्यतन्त्रं विशेष्यः। युवा एव राजा युवराजः। राज्यस्य तंत्रम राज्यतंत्रम और वह युवराज सारे राज्यतंत्र का अवलोकन किया। सुविनीतः सः प्रिय आसीत् जनकस्य। सुविनीतः अकारान्तः पुल्लिङ्गः सुविनीत शब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। प्रियः अकारान्तः पुल्लिङ्गः प्रिय शब्दः प्रथमा विभक्तिः एकवचनं। आसीत् असभुवि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। जनकस्य अकारान्तः पुल्लिङ्गः जनक शब्दः षष्ठी विभक्तिः एकवचनं। सुविनीतः सः विशेषणे प्रियः विशेष्यः। विनयशील वह पिता का प्रिय था। धनुर्विद्यायां निपुणः भूत्वा अजयत् सकलान् शत्रून्। धनुर्विद्यायां आकारान्तः स्त्रीलिङ्गः धनुर्विद्या शब्दः सप्तमे विभक्तिः एकवचनं। निपुणः अकारान्तः पुल्लिङ्गः निपुण शब्दः प्रथमा विभक्तिः एकवचनं। भूत्वा अव्ययः अजयत्
जीजये धातुः लङ्लकार प्रथमपुरुषः एकवचनं सकलान् अकारान्तः पुल्लिङ्गः सकलशब्दः द्वितीया विभक्तिः बहुवचनं शत्रून् उकारान्तः पुल्लिङ्गः शत्रुशब्दः द्वितीया विभक्तिः बहुवचनं सकलान् विशेषणं शत्रून् विशेष्यः धनुषः विद्या धनुर्विद्या तस्यां धनुर्विद्यायां धनुर्विद्या में निपुण सारे शत्रुओं को धनुर्विद्या में निपुण होकर सारे शत्रुओं को जीता राजनीत्यां कुशलः सन् रक्षितवान् प्रजानयेन राजनीत्यां ईकारान्तः स्त्रीलिङ्गः राजनीति इकारान्तः स्त्रीलिङ्गः राजनीतिशब्दः सप्तमी विभक्तिः एकवचनं कुशलः अकारान्तः पुल्लिङ्गः कुशलशब्दः प्रथमा विभक्तिः एकवचनं सन् तकारान्तः पुल्लिङ्गः सत् शब्दः प्रथमा विभक्तिः एकवचनं रक्षितवान् तकारान्तः पुल्लिङ्गः रक्षितवत् शब्दः प्रथमा विभक्तिः एकवचनं प्रजा आकारान्तः स्त्रीलिङ्गः प्रजाशब्दः प्रथमा विभक्तिः एकवचनं नयेन अकारान्तः पुल्लिङ्गः नयशब्दः तृतीया विभक्तिः एकवचनं राज्यः नीतिः राजनीतिः तस्यां राजनीत्यां राजनीति में कुशल होकर नीति से प्रजा की रक्षा की क्रीडासु चतुरः जनानां स्तुतिपात्रम् अभवत् क्रीडासु आकारान्तः स्त्रीलिङ्गः क्रीडा शब्दः सप्तमी विभक्तिः बहुवचनं चतुरः अकारान्तः पुल्लिङ्गः चतुरशब्दः प्रथमा विभक्तिः एकवचनं जनानाम् अकारान्तः पुल्लिङ्गः जनशब्दः षष्ठी विभक्तिः बहुवचनं स्तुतिपात्रम् अकारान्तः नपुंसकलिङ्गः स्तुतिपात्रशब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं खेलों में चतुर लोगों का स्तुति पात्र हुआ स्वधर्मे निरतश्च सदा सन्मार्गेण अवर्तत स्वधर्मे अकारान्तः पुल्लिङ्गः स्वधर्मशब्दः सप्तमी विभक्तिः एकवचनं निरतः अकारान्तः पुल्लिङ्गः निरतशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः सदा अव्ययः सन्मार्गेण अकारान्तः पुल्लिङ्गः सन्मार्गशब्दः तृतीया विभक्तिः एकवचनम् अवर्तत वृत्तुवर्तने धातुः लङ्लकार प्रथमपुरुषः एकवचनं स्वस्य धर्मः स्वधर्मः तस्मिन् स्वधर्मे सच्चासो मार्गश्च सन्मार्गः तेन सन्मार्गेण अपने धर्म में निरत सदा सन्मार्ग से चला तदानीं सन्तुष्टाः सुशीलाश्च अभवन् सर्वाः प्रजाः तदानीम् अव्ययः सन्तुष्टाः अकारान्तः पुल्लिङ्गः सन्तुष्टशब्दः आकारान्तः स्त्रीलिङ्गः सन्तुष्टा शब्दः प्रथमा विभक्तिः बहुवचनं सुशीलाः आकारान्तः स्त्रीलिङ्गः सुशीला शब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः अवसन् वसनिवासे धातुः लङ्लकार प्रथमपुरुषः बहुवचनं सर्वाः आकारान्तः सर्वनाम स्त्रीलिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं प्रजाः आकारान्तः स्त्रीलिङ्गः प्रजाशब्दः प्रथमा विभक्तिः बहुवचनं सन्तुष्टाः सुशीलाः सर्वाः विशेषणानि प्रजाः विशेष्यः तस्मिन् काले तदानीं सुष्ठुशीलं यस्य सः सा सुशीला ते ताः सुशीलाः तब सारी प्रजाएं संतुष्ट और सुशील रहे समृद्धः सः देशः समृद्धः अकारान्तः पुल्लिङ्गः समृद्धशब्दः प्रथमा विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं देशः अकारान्तः पुल्लिङ्गः देशशब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं समृद्धः सः विशेषणे देशः विशेष्यः वह देश समृद्ध है काले अवर्षत् पर्जन्यः काले अकारान्तः पुल्लिङ्गः कालशब्दः सप्तमी विभक्तिः एकवचनं अवर्षत् वृषुसेचने धातुः
लङ् लकार प्रथमपुरुषः एकवचनं पर्जन्यः अकारान्तः पुल्लिङ्गः पर्जन्य शब्दः प्रथमा विभक्तिः एकवचनं। बादल समय पर बरसा। न कश्चित् रोगो जनान् अपीडयत्। न अव्ययः कश्चित् अव्ययः रोगः अकारान्तः पुल्लिङ्गः रोगशब्दः प्रथमा विभक्तिः एकवचनं जनान्। अकारान्तः पुल्लिङ्गः जनशब्दः द्वितीया विभक्तिः बहुवचनं अपीडयत्। पीड अवगाहने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। कश्चित् विशेषणं रोगः विशेष्यः। न कोई रोग लोगों को पीड़ित किया। न कोई रोग लोगों को पीड़ित किया। विरल एव अपमृत्युः तत्र। विरलः अकारान्तः पुल्लिङ्गः विरलशब्दः प्रथमा विभक्तिः एकवचनं एव अव्ययः। अपमृत्युः उकारान्तः पुल्लिङ्गः अपमृत्युशब्दः प्रथमा विभक्तिः एकवचनं तत्र अव्ययः। वहाँ असामयिक मृत्यु विरले ही होती है। अपकृष्टः दुष्टहेतुजन्यत्वेन मृत्युः अपमृत्युः। स्तोकान्येव पातकानि। स्तोकानि अकारान्तः नपुंसकलिङ्ग स्तोकशब्दः प्रथमा विभक्तिः बहुवचनं एव अव्ययः। पातकानि अकारान्तः नपुंसकलिङ्ग पातकशब्दः प्रथमा विभक्तिः बहुवचनम्। अपराध थोड़े ही। अपरो रामचंद्र इव स युवराजो अभवत्। अपरः सर्वनाम पुल्लिंग अपर शब्दः प्रथमा विभक्तिः एकवचनं। रामचंद्रः अकारान्तः पुल्लिङ्गः रामचंद्र शब्दः प्रथमा विभक्तिः एकवचनं इव अव्ययः। सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। युवराजः अकारान्तः पुल्लिङ्गः युवराज शब्दः प्रथमा विभक्तिः एकवचनं। अभवत् भूसत्तायां धातुः लङ् लकार प्रथमपुरुषः एकवचनं। अपरः विशेषणं रामचंद्रः विशेष्यः। सः विशेषणं युवराजः विशेष्यः। दूसरा वह युवराज रामचंद्र जैसा हुआ। अथ कदाचित् स नगरस्थं कारागृहं परीक्षितुम् अगच्छत्। अथ अव्ययः कदाचित् अव्ययः। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। नगरस्थं अकारान्तः नपुंसकलिङ्ग नगरस्थ शब्दः द्वितीया विभक्तिः एकवचनं। कारागृहम् अकारान्तः नपुंसकलिङ्ग कारागृह शब्दः द्वितीया विभक्तिः एकवचनं। परीक्षितुम् अव्ययः। अगच्छत् गम्लरि गतौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं। किसी समय वह नगर में स्थित कारागृह का परीक्षण करने गया। तत्र आसन पंचबंदिनः। तत्र अव्ययः आसन असभुवि धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। पंच नकारान्तः पुल्लिङ्गः पंचम शब्दः प्रथमा विभक्तिः बहुवचनं। बंदिनः नकारान्तः पुल्लिङ्गः बंदिन शब्दः प्रथमा विभक्तिः बहुवचनं। वहाँ 5 बंदी थे। तान बंदिनः प्रति स राजपुत्रो गत्वा अपृच्छत्। तान सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः बहुवचनं। बंदिनः नकारान्तः पुल्लिङ्गः बंदिन शब्दः द्वितीया विभक्तिः बहुवचनं। प्रति अव्ययः। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। राजपुत्रः अकारान्तः पुल्लिङ्गः राजपुत्र शब्दः प्रथमा विभक्तिः एकवचनं। गत्वा अव्ययः। अपृच्छत् पृच्छन् जीप्सायां धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तान् विशेषणं बंदिनः विशेष्यः। सः विशेषणं राजपुत्रः विशेष्यः। राज्यः पुत्रः राजपुत्रः। वह राजपुत्र उन बंदियों के पास जाकर पूछा। किमर्थं भोः अत्र स्थापिता यूयं। किमर्थं अव्ययः भोः अव्ययः अत्र अव्ययः स्थापिताः अकारान्तः पुल्लिङ्गः स्थापित शब्दः प्रथमा विभक्तिः बहुवचनं। यूयं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः बहुवचनं। तुम सब यहाँ किस लिए रखे गए। को अपराधः कृतो युष्माभिः इति। कः
सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपराधः अकारान्तः पुल्लिङ्गः अपराधशब्दः प्रथमा विभक्तिः एकवचनं कृतः अकारान्तः पुल्लिङ्गः कृतशब्दः प्रथमा विभक्तिः एकवचनं युष्माभिः सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः बहुवचनम् इति अव्ययः। कः विशेषणम् अपराधः विशेष्यः। तुम्हारे द्वारा कौन सा अपराध किया गया। ततः प्रथमो बंदी प्रत्यभाषत ततः अव्ययः प्रथमः अकारान्तः पुल्लिङ्गः प्रथमशब्दः प्रथमा विभक्तिः एकवचनं बंदी नकारान्तः पुल्लिङ्गः बन्दिन् शब्दः प्रथमा विभक्तिः एकवचनं प्रत्यभाषत प्रतिपूर्वक भाषाव्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। उसके बाद प्रथमः विशेषणं बंदी विशेष्यः। उसके बाद पहला बंदी प्रत्युत्तर देता है। भो महाराज न कोऽपि अपराधः कृतः मया। भो अव्ययः महाराज अकारान्तः पुल्लिङ्गः महाराज शब्दः संबोधन एकवचनं न अव्ययः कः सर्वनाम पुल्लिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं अपि अव्ययः अपराधः अकारान्तः पुल्लिङ्गः अपराधशब्दः प्रथमा विभक्तिः एकवचनं कृतः अकारान्तः पुल्लिङ्गः कृतशब्दः प्रथमा विभक्तिः एकवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। कः विशेषणम् अपराधः विशेष्यः। हे महाराज मेरे द्वारा कोई भी अपराध नहीं किया गया। अकारणम् एव अहम् अस्मिन् कारागृहे स्थापितोऽस्मि इति। अकारणम् अकारान्तः नपुंसकलिङ्ग अकारणशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अस्मिन् सर्वनाम नपुंसकलिङ्ग इदं शब्दः सप्तमी विभक्तिः एकवचनं कारागृहे अकारान्तः नपुंसकलिङ्ग कारागृह शब्दः सप्तमी विभक्तिः एकवचनं स्थापितः अकारान्तः पुल्लिङ्गः स्थापितशब्दः प्रथमा विभक्तिः एकवचनम् अस्मि असभुवि धातुः लट् लकार उत्तमपुरुषः एकवचनम् इति अव्ययः। अस्मिन् विशेषणं कारागृहे विशेष्यः। मैं इस कारागृह में अकारण ही रखा गया हूँ ऐसा। द्वितीयो अवदत् द्वितीयः अकारान्तः पुल्लिङ्गः द्वितीय शब्दः प्रथमा विभक्तिः एकवचनम् अवदत् वदव्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनं द्वयोः पूर्णः द्वितीयः। दूसरे ने दूसरा बोला देव अहमपि न किंचित् पातकम् अकरवम् इति। देव अकारान्तः पुल्लिङ्गः देवशब्दः संबोधन एकवचनम् अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः न अव्ययः किंचित् अव्ययः पातकम् अकारान्तः नपुंसकलिङ्ग पातकशब्दः द्वितीया विभक्तिः एकवचनम् अकरवम् डुक्रियकरणे धातुः लङ् लकार प्रथमपुरुष लङ् लकार उत्तमपुरुषः एकवचनम् इति अव्ययः। हे देव मैं भी किसी अपराध को नहीं किया ऐसा। तृतीयो अभणत् तृतीयः अकारान्तः पुल्लिङ्गः तृतीय शब्दः प्रथमा विभक्तिः एकवचनम् अभणत् भणशब्दार्थाः धातुः लट् लङ् लकार प्रथमपुरुषः एकवचनं त्रयाणां पूर्णः तृतीयः। तीसरा बोला ममापि न कश्चित् दोषः इति। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनम् अपि अव्ययः न अव्ययः कश्चित् अव्ययः दोषः अकारान्तः पुल्लिङ्गः दोषशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। मेरा भी कोई दोष नहीं ऐसा। चतुर्थः न्यवेदयत् चतुर्थः अकारान्तः पुल्लिङ्गः चतुर्थ शब्दः प्रथमा विभक्तिः एकवचनं न्यवेदयत् निपूर्वक विदचेतनाख्यान निवासेषु धातुः लङ् लकार प्रथमपुरुषः एकवचनं चतुर्णां पूर्णः चतुर्थः। चौथे ने निवेदन किया मम दायादवचनेन एव अहं बद्धः। मम सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं
दायादवचनेन अकारान्तः नपुंसकलिङ्ग दायादवचनशब्दः तृतीया विभक्तिः एकवचनम् एव अव्ययः अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं बद्धः अकारान्तः पुल्लिङ्गः बद्धशब्दः प्रथमा विभक्तिः एकवचनं दायादस्य वचनं दायादवचनं तेन दायादवचनेन मैं मेरे पुत्र के वचन से ही बंधा गया हूँ न किमपि मे दुश्चरितम् इति न अव्ययः किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं दुश्चरितम् अकारान्तः नपुंसकलिङ्ग दुश्चरितशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः किं विशेषणं दुश्चरितं विशेष्यः मेरा कोई दुराचरण नहीं ऐसा पंचमस्तु युवराजं साष्टांगपातं प्रणम्य सविनयं कथितवान् पंचमः अकारान्तः पुल्लिङ्गः पंचमशब्दः प्रथमा विभक्तिः एकवचनं तु अव्ययः युवराजम् अकारान्तः पुल्लिङ्गः युवराजशब्दः द्वितीया विभक्तिः एकवचनं साष्टांगपातम् अव्ययः प्रणम्य अव्ययः सविनयम् अव्ययः कथितवान् तकारान्तः पुल्लिङ्गः कथितवत् शब्दः प्रथमा विभक्तिः एकवचनं पंचानां पूर्णः पंचमः विनयेन सह सविनयम पांचवा तो युवराज को साष्टांग प्रणाम करके सविनय कहा क्षमस्व भो महाराज क्षमस्व क्षमोष सहने धातु लोट लकार मध्यम पुरुषः एकवचनं भो अव्ययः महाराज अकारान्तः पुल्लिङ्गः महाराज शब्दः संबोधन एकवचनं हे महाराज क्षमा करो अहम अपाहरम कस्यापि पान्थस्य द्रव्यम अहम सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनम् अपाहरम अपपूर्वक हरिहरणे धातुः लङ् लकार उत्तम पुरुषः एकवचनं कस्य सर्वनाम पुल्लिङ्ग किं शब्दः षष्ठी विभक्तिः एकवचनम् अपि अव्ययः पान्थस्य अकारान्तः पुल्लिङ्गः पान्थशब्दः षष्ठी विभक्तिः एकवचनं द्रव्यम् अकारान्तः पुल्लिङ्गः द्रव्यशब्दः द्वितीया विभक्तिः एकवचनम् अकारान्तः नपुंसकलिङ्ग द्रव्यशब्दः द्वितीया विभक्तिः एकवचनम् कस्य विशेषणं पान्थस्य विशेष्यः पथि कुशलः पंथानं नित्यं गच्छति इति पान्थः मैंने किसी पथिक के धन को चुराया एतत् पापम आचरितं मया एतत् सर्वनाम नपुंसकलिङ्ग एतत् शब्दः प्रथमा विभक्तिः एकवचनं पापम् अकारान्तः नपुंसकलिङ्ग पापशब्दः प्रथमा विभक्तिः एकवचनम् आचरितम् अकारान्तः नपुंसकलिङ्ग आचरितशब्दः प्रथमा विभक्तिः एकवचनं मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनम् एतत् आचरितं विशेषणे पापं विशेष्यः मेरे द्वारा यह पाप किया गया मेरे द्वारा यह पाप किया गया तदर्थम उचितम एव अयं मे दंडः प्राप्तः इति तदर्थम अव्ययः उचितम अकारान्तः नपुंसकलिङ्ग उचित शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं मे सर्वनाम अस्मत् शब्दः चतुर्थी विभक्तिः एकवचनं दण्डः अकारान्तः पुल्लिङ्गः दण्डशब्दः प्रथमा विभक्तिः एकवचनं प्राप्तः अकारान्तः पुल्लिङ्गः प्राप्तशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः उसके लिए मुझे उचित ही यह दंड मिला ततः सह राजपुत्रः अभाषत ततः अव्ययः सह सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं राजपुत्रः अकारान्तः पुल्लिङ्गः राजपुत्रशब्दः प्रथमा विभक्तिः एकवचनम् अभाषत भाषाव्यक्तायां वाचि धातुः लङ् लकार प्रथमपुरुषः एकवचनम् सह विशेषणं राजपुत्रः विशेष्यः उसके बाद वह राजपुत्र बोला ननु सत्यं तव वचनं ननु अव्ययः सत्यं
अकारान्तः नपुंसकलिंग सत्य शब्दः प्रथमा विभक्तिः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं वचनम् अकारान्तः नपुंसकलिंग वचन शब्दः प्रथमा विभक्तिः एकवचनं सत्यम विशेषणम वचनम विशेष्य। निश्चय से तेरा वचन सत्य है। त्वमेव खलु अपराधी त्वं सर्वनाम युष्मत् शब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः खलु अव्ययः अपराधी नकारान्तः पुल्लिङ्गः अपराधिन् शब्दः प्रथमा विभक्तिः एकवचनं तू ही अपराधी है। परमेते चत्वारो बन्दिनः नापराधिनः परम अव्ययः एते सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं चत्वारः रेफान्त चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं बन्दिनः नकारान्तः पुल्लिङ्गः बन्दिन् शब्दः प्रथमा विभक्तिः बहुवचनं न अव्ययः अपराधिनः नकारान्तः पुल्लिङ्गः अपराधिन् शब्दः प्रथमा विभक्तिः बहुवचनं एते चत्वारः अपराधिनः विशेषणानि बन्दिनः विशेष्यः। पर ये चारों बंदी अपराधी नहीं। एतेषां सज्जनानां सन्निधौ त्वया वासः न कर्तव्यः। एतेषां सर्वनाम पुल्लिंग एतत् शब्दः षष्ठी विभक्तिः बहुवचनं सज्जनानाम् अकारान्तः पुल्लिंगः सज्जन शब्दः षष्ठी विभक्तिः बहुवचनं सन्निधौ इकारान्तः स्त्रीलिंगः सन्निधि शब्दः सप्तमी विभक्तिः बहुवचनं त्वया सर्वनाम युष्मत् शब्दः तृतीया विभक्तिः एकवचनं वासः अकारान्तः पुल्लिङ्गः वासशब्दः प्रथमा विभक्तिः एकवचनं न अव्ययः कर्तव्यः अकारान्तः पुल्लिङ्गः कर्तव्यशब्दः प्रथमा विभक्तिः एकवचनं एतेषां विशेषणं सज्जनानां विशेष्यः। इन सज्जनों के पास तेरे द्वारा निवास नहीं करना चाहिए। इत्युक्त्वा स तं पंचमं बन्दिनम् अमोचयत् इति अव्ययः उक्त्वा अव्ययः सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं पंचमम् अकारान्तः पुल्लिंगः पंचम शब्दः द्वितीया विभक्तिः एकवचनं बन्दिनं नकारान्तः पुल्लिंगः बन्दिन् शब्दः द्वितीया विभक्तिः एकवचनं अमोचयत् मुचुलरी मोचने धातुः लङ्लकार प्रथम पुरुषः एकवचनं तं पंचमं विशेषणं बन्दिनं विशेष्यः। ऐसा कहकर वह उस पांचवें बंदी को छोड़ दिया। लोभमूलानि पापानि व्याधयो रसमूलकाः स्नेहमूलानि दुःखानि त्रीणि त्यक्त्वा सुखी भवेत्। लोभमूलानि अकारान्तः नपुंसकलिंग लोभमूल शब्दः प्रथमा विभक्तिः बहुवचनं पापानि अकारान्तः नपुंसकलिंग पाप शब्दः प्रथमा विभक्तिः बहुवचनं व्याधयः इकारान्तः पुल्लिङ्गः व्याधि शब्दः प्रथमा विभक्तिः बहुवचनं रसमूलकाः अकारान्तः पुल्लिङ्गः रसमूलक शब्दः प्रथमा विभक्तिः बहुवचनं स्नेहमूलानि अकारान्तः नपुंसकलिंग स्नेहमूल शब्दः प्रथमा विभक्तिः बहुवचनं दुःखानि अकारान्तः नपुंसकलिंग स्नेह दुःख शब्दः प्रथमा विभक्तिः बहुवचनं त्रीणि नपुंसकलिंग त्रि शब्दः द्वितीया विभक्तिः बहुवचनं त्यक्त्वा अव्ययः सुखी नकारान्तः पुल्लिङ्गः सुखिन् शब्दः प्रथमा विभक्तिः बहुवचनं भवेत् भूसत्तायां धातुः विधिलिंग लकार प्रथम पुरुषः एकवचनं लोभमूलानि विशेषणं पापानि विशेष्यः रसमूलकाः विशेषणं व्याधयः विशेष्यः स्नेहमूलानि विशेषणं दुःखानि विशेष्यः। लोभः मूलं येषां तानि लोभमूलानि रसः मूलं येषां ते रसमूलकाः स्नेहः मूलं येषां तानि स्नेहमूलानि। लोभ पाप के कारण होते हैं, रस व्याधियों के कारण होते हैं, स्नेह दुखों के कारण होते हैं। इन तीनों को छोड़कर सुखी होना चाहिए।
वदेत् सत्यं न वदेच्चानृतं कदा पश्चात्तापाद्वदन् सत्यं बन्दी मुक्तश्च बन्धनात्। वदेत् वदव्यक्तायां वाचे धातुः विधिलिंग लकार प्रथम पुरुषः एकवचनं सत्यम् अकारान्तः नपुंसकलिंग सत्य शब्दः द्वितीया विभक्तिः एकवचनं। वदेत् वदव्यक्तायां वाचे धातुः विधिलिंग लकार प्रथम पुरुषः एकवचनं सत्यम् अकारान्तः नपुंसकलिंग सत्य शब्दः द्वितीया विभक्तिः एकवचनं न अव्ययः। वदेत् वदव्यक्तायां वाचे धातुः विधिलिंग लकार प्रथम पुरुषः एकवचनं अनृतम् अकारान्तः नपुंसकलिंग अनृत शब्दः द्वितीया विभक्तिः एकवचनं कदा अव्ययः। पश्चात्तापात् अकारान्तः पुल्लिङ्गः पश्चात्ताप शब्दः पंचमी विभक्तिः एकवचनं वदन् तकारान्तः पुल्लिङ्गः वदत् शब्दः प्रथमा विभक्तिः एकवचनं सत्यम् अकारान्तः नपुंसकलिंग सत्य शब्दः प्रथमा द्वितीया विभक्तिः एकवचनं बन्दी नकारान्तः पुल्लिङ्गः बन्दिन् शब्दः प्रथमा विभक्तिः एकवचनं मुक्तः अकारान्तः पुल्लिङ्गः मुक्त शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। बन्धनात् अकारान्तः नपुंसकलिंग बन्धन शब्दः पंचमी विभक्तिः एकवचनं। सत्य बोलना चाहिए, कभी झूठ नहीं बोलना चाहिए। पश्चात्ताप से सत्य बोलता हुआ बंदी बंधन से मुक्त हुआ। इति चतुस्त्रिंशः पाठः।